तत्र पश्यतु चक्षुः विषयः इत्यर्थेपि विषयशब्दस्य इन्द्रिय तत्र पश्यतु चक्षुः विषयः रूपमिति क्वचित् अन्यत्र आवृत्तो वर्तते। पुनः पश्य यथा मत्स्यानां विषयो जलमिति तदपि अस्ति, अन्यत्र नास्ति इति गम्यते। प्रकृते तु देवदत्त विषयो अनुवाको इति वदन्ति अत्यन्तपरिशीलिते वर्तते। तत्र विषयशब्देन अत्यन्तपरिशीलिते अर्थे अवगते सति अनुवागादि व्यावृत्ति अर्थं देशग्रहणम्। अर्थात् एतत् सर्वं अयं विषयशब्दः भिन्न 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 अर्थे भवति। तत्र एकः अर्थः अस्ति अत्यन्तपरिशीलितः। तर्हि अत्यन्तपरिशीलितार्थं स्वीकरोति चेदपि तत्र पुनः अति भवितुमर्हति। तेन कारणेन तस्य विवरणार्थम् आचार्यः देशे इति अपि उक्तवान्। एवम् अत्यन्तप्रसिद्धे देशे गम्यमाने अणादयः प्रत्ययाः स्युः इति अर्थः। इति एतस्य सारांशः। अत्यन्तप्रसिद्धे देशवाचके देशे गम्यमाने अणादयः प्रत्ययाः भवन्ति। यदा उदाहरणं शिबीनां विषयः देशः, शिबीनां विषयः देशः इति उदाहरणं। किं शैबः, शिबीनां विषयः देशः। शिबि महाभारते उशीनरः इति प्रदेशः, उशीनरः तद्वस्तुतः शिबीनां प्रदेशः उशीनरः। तत्र शिबिम् इति अस्ति, तत्र तेषां स्थानं पंजाब मध्ये अस्ति। एतत् सर्वम् इदानीं शिबि इति शब्दात् अण् प्रत्ययः, शिबि इति शब्दात् अण् प्रत्ययः नकारस्य लोपे शिबि आ आदिवृद्धि शैबी आ आदिवृद्धि भवति शैबी आ यस्यति च इति इकारलोपः शैब इ शैबी क्षम्यतां शैब अण्प्रत्ययः इन् आगतं मुखे। पूर्वम् इन् इति कृत्वा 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 इदानीमपि इन्नेव मुखे आगतम्। अण् अस्ति। शिबि शिबि अण् शिबि आ आदिवृद्धि शैबि आ यस्यति च इति इकारलोपः शैब आ शैब सुप्रत्ययरुक्ते विसर्गे शैबः इति प्रदेशः। अर्थात् शिबीनां विषयः, विषयः इत्युक्ते देशः, अत्र विषयः इति देशः। शिबीनां विषयः देशः इत्यर्थे शैबः इति। देशे इति किमर्थम् इति प्रश्नः। देशे इति किमर्थं तत्र तदेतावत्पर्यन्तं मया सम्पूर्णं प्रतिपादितं। तस्य देशे इति शब्दस्य प्रयोजनं नाम देवदत्तस्य विषयः इत्यादि तत्र अनुवाकः इत्यादि अर्थः भवति। तत्र देवदत्तस्य विषयः इत्यर्थे देवदत्तशब्दात् किं न भवति, देवदत्तशब्दात् अण् न भवति। किमर्थं न भवति? अत्र अनुवाकः इति विषयः देशवाचकत्वं नास्ति। यत्र देशवाचकत्वं भवति तत्रैव अस्य सूत्रस्य प्रवृत्ति, तत्रैव अणादिप्रत्ययाः भवन्ति। यत्र यत्र देशवाचकत्वं नास्ति तत्र अस्य सूत्रस्य प्रवृत्तिः मा भवतु इति कृत्वा सूत्रे किं देशः इति आचार्यस्य प्रयोगः। तेन कारणेन अत्र पश्यतु देवदत्तस्य विषयः किमस्ति? अत्र विषयः अनुवाकः अस्ति, न तु देशः, न तु देशः। तेन कारणेन देवदत्तस्य विषयः इत्यर्थे देवदत्तशब्दात् अण् प्रत्ययः न भवति इत्यर्थः। देवदत्तस्य विषयः इति दैवदत्तम् इति शब्द दैवदत्तः इति प्रयोगः न भवति।
दैवदत्तः इति प्रयोगः न भवति। किमर्थं? तत्र किं नास्ति? देशवाचकत्वं नास्ति इत्यर्थः। यत्र देशवाचकत्वं भवति तत्रैव एते प्रत्ययाः भवन्ति, अन्यत्र न भवति इत्यर्थः। राजन्यादिभ्यो वुञ्, राजन्यादिभ्यो वुञ्, राजन्यादिभ्यो वुञ् इति तत्र विषयः देशे, विषयो देशे इति अनुवर्तते। तस्य विषयो देश इत्यर्थे राजन्यादिभ्यः षष्ठ्यन्तेभ्यः वुञ् स्यात् इत्यर्थः। वुञ् प्रत्ययः भवति। राजन्यादिभ्यः, राजन्यादि गणः अस्ति, राजन्यादिगणः अस्ति गणपाठे। राजन्य, आमृत, बाभ्रव्य, शालङ्कायन, दैव, दैवयातव, तदनन्तरं जालन्धरायण इत्यादि भिन्न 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 शब्दाः भवन्ति। तेभ्यः शब्देभ्यः किं भवति? तेषां देशः इत्यर्थे, तस्य देशः, तस्य विषयः इत्यर्थे किं भवति? वुञ् प्रत्ययः भवति। अणः अपवादः, वुञ् प्रत्ययः स्यात् इत्यर्थः। अणः अपवादः। उदाहरणं राजन्यकः इति शब्दः। राजन्यकः इति शब्दः राजकुमाराणां, राजन्यानां विषयः देशः। राजन्यो नाम राजकुमारः। राजन्यानां देशः, राजन्यानां विषयो देशः इत्यर्थः। राजन्य शब्दात् वुञ् प्रत्ययः अनेन सूत्रेण। राजन्य शब्दात् वुञ् प्रत्ययः। राजन्य वु योरनाकौ इति सूत्रेण अक आदेशः। राजन्य अक, राजन्य अक। यस्येति च इति अकारलोपः। राजन्य अक, राजन्यक। राजन्य अक, राजन्यक। सुप्रत्ययरुत्ते विसर्गे राजन्यकः इति शब्दः। इत्युक्ते राजन्यानां विषयः देशः इत्यर्थे राजन्यकः इति शब्दः। प्रत्ययद्वयं विधीयते अग्रिमे सूत्रे। सूत्रं पठतु। भौरिक्याद्यैषु कार्यादिभ्यो विधल्भक्तलौ इति सूत्रम्। प्रत्ययद्वयमस्ति, किञ्चित् विचित्रप्रत्ययौ। विधल भक्तल इति प्रत्ययद्वयम्। किं किमस्ति? प्रत्ययद्वयं किमस्ति? एकः प्रत्ययः विधल, अपरः प्रत्ययः भक्तल इति प्रत्ययः। तल् प्रत्ययं वयं तु दृष्टवन्तः, एतत् किञ्चित् भिन्नं। विधल इति प्रत्ययः, भक्तल इति प्रत्ययः। भौरिक्य, भौरिक्याद्यैः, भौरिक्याद्यैः ऐषु कार्यादिभ्यः गणद्वयम्। भौरिकी आदिशब्देभ्यः विधल प्रत्ययः भवति। ऐषुकारी इत्यादिभ्यः शब्देभ्यः गणपाठः अस्ति। भौरिकी इति गणः, ऐषुकारी इति गणः। भौरिकी गणात् विधल प्रत्ययः भवति तेषां देशः इत्यर्थे, तस्य देशः इत्यर्थे।
तस्य विषयः देशः। ऐषुकारी इति गणपठितशब्देभ्यः भक्तल् इति प्रत्ययः भवति। तेषां निवासः तेषां देशः इत्यर्थे। विथल भक्तल भौरिकी भौलिकी चौपयता इत्यादि शब्दाः भवन्ति। काणेय वाणिजग ऐषुकारी सारस्यायन सारसायन चांद्रायण द्वाक्षायण व्याक्षायण औडायन नौलानय खाडायन दासमित्री दासमित्रायण शौद्रायण दाक्षायण इत्यादि शब्दाः भवन्ति। कुतः? ऐषुकारी गणः ऐषुकारी गणः इति भवति। इति गणद्वयम्। प्रथमगणात् भौरिक्यादिगणात् विथल्, ऐषुकारी इत्यादि गणात् भक्तल् इति भवति। भौरिकीणां विषयः देशः भौरिकी भौरिकी विथम् इति अस्ति। भौरिकीणां विषयः देशः भौरिकी विथम्। बंगालप्रदेशे बंगालस्य समतटे दक्षिणबंगाल इति वदति। दक्षिणबंगप्रदेश दक्षिणबंगप्रदेशस्य भौरिकी इति नाम। भौरिकी इत्युक्ते दक्षिणबंगप्रदेशः भौरिकी। तत्र समुद्रगुप्तस्य कालखण्डे तस्य कालस्य स्तम्भलेखेषु एतत् दृश्यते इति दृश्यते अत्र। भौरिकी तर्हि कथं भवति? भौरिकी इति शब्दः भौरिकीणां विषयः देशः इति विग्रहवाक्यम्। भौरिकीणां विषयः देशः इति। भौरिकीणां विषयः देशः भौरिकी शब्दः तस्मात् विथल् प्रत्ययः। विथल् प्रत्यये लकारस्य लोपः विथ। भौरिकी विथ भौरिकी विथ भौरिकी विथ भौरिकी विथ। अभवत् भौरिकी विथ इति सुप्रत्ययामादेशे पूर्वरूपे भौरिकी विथम् इति। एवमेव तस्मिन् गणे अन्यः कश्चन शब्दः अस्ति भौलिकी शब्दः। भौलिकी समानमस्ति रलयोर् अभेदः। भौरी भौलिका समान। भौलिकीनां विषयः देशः इत्यर्थे भौलिकीनां विषयः देशः इत्यर्थे भौलिकी शब्दादपि एवमेव विधल् लोपः। तर्हि भौलिकी भौलिकी विथ भौलिकी विथ इति प्रातिपदिकं। सुप्रत्यये अमादेशे पूर्वरूपे भौलिकी विथम् इति। ऐषुकारी गणस्य अपि उदाहरणं पश्यामः। ऐषुकारी अर्थात कुरु प्रदेशः कुरु जनपदमस्ति। कुरु जनपदं तत्र इषुकारः अथवा इषुकारो नाम कश्चन नगरविशेषः। इषुकारः इति कुरु जनपदे कश्चन नगरविशेषः अस्ति। एवं तस्य ऐषुकारी इति शब्दः आगतः तस्मात्। एवं ऐषुकारी
अर्थात किमस्ति ऐषुकारी इत्युक्ते किमस्ति ऐषुकारीणां विषयः देशः ऐषुकारीणां विषयः देशः इत्यर्थे ऐषुकारी शब्दात् भक्तल प्रत्ययः भक्तल ऐषुकारी भक्त ऐषुकारी भक्त पूर्ववत् ऐषुकारी भक्त सुप्रत्यय आदेश ऐषुकारी भक्तम् इति सारसायन भक्तम् इत्यपि अस्ति सारसायन भक्तम् अपि प्रदेशस्य नाम किमपि अस्ति सारसायनानां विषयः देशः सारसायनानां विषयः देशः सारसायनानां विषयः देशः इति किमस्ति सारसायनभक्तम् इति सारसायनभक्तम् इति रूपं सारसायनभक्तम् इति रूपं सारसायनभक्तम् इति तत्रापि एवमेवं भवति इति अत्र सर्वेषां शब्दानां नपुंसकलिङ्गत्वम् अस्ति तत्रापि मनोरमाकारः वदति इह नपुंसकत्वं लोकात् लौकिकप्रयोगः एवं लोके प्रयोगः अस्ति इति कृत्वा तदनुवर्तते इति इह नपुंसकत्वं लोकात् इति नपुंसकत्वं लोकात् इति अस्ति अग्रिमं सूत्रं किमस्ति सो अस्य आदिरिति छन्दसः प्रगाधेषु इति अग्रिमं सूत्रं किमस्ति स अस्य आदिरिति छन्दसः प्रगाधेषु प्रगाधेषु अर्थात् तत्र किमस्ति सः अस्य आदिः इति छन्दसः प्रगाधेषु इति तत्र पदच्छेदः किं किमस्ति सः अस्य आदिः इति छन्दसः प्रगाधेषु तत्र प्रगाध शब्दस्य एवम् अर्थः अस्ति ऋद्वयम् आम्नातं पादावृत्त्या ऋत्रयं सम्पद्यते इति स च सम्प्रगाथ इति छन्दोगसूत्रे बहुवृचसूत्रे च प्रसिद्धम् सम्प्रगाथ इति शब्दः प्रगाथ शब्दः कुत्र प्रसिद्धं बहुवृचसूत्रे छन्दोगसूत्रे च वैदिकविषयः छन्दोगसूत्रे च प्रगाथ शब्दः प्रसिद्धः षष्ठी एकवचन स्थाने सप्तमी बहुवचनम् आर्षम् इति तत्र वस्तुतः षष्ठी एकवचनम् आवश्यकं कुत्र सास्य देवतः इति छन्दसः प्रगाधेषु इति तत्र सप्तमी दृश्यते सप्तमी बहुवचनं दृश्यते वस्तुतः तत्र किम् आवश्यकं षष्ठी एकवचनम् आवश्यकं प्रगाधस्य छन्दसः प्रगाधस्य सः अस्य आदिः इति छन्दसः प्रगाधस्य इति तस्मिन् अर्थे अण् प्रत्ययः भवति इत्यर्थः इत्युक्ते तस्य आशयः कः इति वदामि प्रथमान्त समर्थ छन्दोवाची प्रातिपदिकात् छन्दसः छन्दोवाची प्रातिपदिकात् छन्दसः षष्ट्यर्थे अस्य इत्यर्थे छन्दसः षष्ट्यर्थे अस्य इत्यर्थे प्रगाधः अभिधेयः अस्ति चेत् प्रगाधः अभिधेयः अस्ति चेत् प्रगाधो नाम पूर्वं मया प्रतिपादितं तत्र ऋग्द्वयं त्रयं वा तस्य पादावृत्ति आम्नातं भवति तत् प्रगाधे अभिधेये
अणादिप्रत्ययाः भवन्ति। उदाहरणेन इतोपि स्पष्टं भवति। प्रगाथेषु किं भवति, अणादिप्रत्ययाः भवन्ति इत्यर्थः। प्रगाथः इति कश्चन मन्त्रभागः, अर्थात् ग्रुप् ऑफ हिम्स्, मन्त्रभागः, मन्त्राणाम् एकं ग्रुप् अस्ति, तत्र प्रगाथः। यदा एकम् उदाहरणं पश्यामः, पंक्तिः आदिः अस्य इति पाङ्क्तः प्रगाथः। पश्यतु, पाङ्क्तः इति एकः प्रगाथः, मन्त्रभागः प्रगाथः। पाङ्क्तः मन्त्रभागः। पाङ्क्त इत्युक्ते किमस्ति? प्रगाथः। पंक्ति इति अस्ति, पंक्ति, पंक्ति छन्द, छन्दः भवति। 40 अक्षराणि भवन्ति तत्र। पंक्ति इति एक, यदा गायत्री त्रिष्टुप इत्यादिकम् अस्ति खलु, गायत्री अस्ति, त्रिष्टुप अस्ति, इत्यादि इत्यादि छन्दः सः भवन्ति तत्र। एवम् एकः छन्दः अस्ति, किमस्ति, पंक्ति। तत्र कति वर्णाः भवन्ति? 40 वर्णाः। तर्हि पंक्तिः छन्दस्का ऋक् आदिः तस्य प्रगाथस्य सः इति विग्रहवाक्यं। किमस्ति? पंक्तिश्छन्दस्का ऋक् आदिः यस्य। पंक्तिश्छन्दस्का, अत्र मनोरमायामस्ति एतत् सर्वं। पंक्तिश्छन्दस्का ऋक् आदिः यस्य प्रगाथस्य सः पाङ्क्तः प्रगाथः इत्युच्यते इत्यर्थः। पंक्तिच्छन्दस्का, पंक्तिच्छन्दस्य वर्तमान ऋक् आदिः यस्य, अर्थात् एक प्रगाथ, तस्य आदौ कीदृश ऋक् भवति? पंक्तिच्छन्दस्का ऋक् भवति इति। प्रगाथः, प्रगाथस्य आदौ किं भवति? एक ऋक् भवति। तद् ऋक् कस्मिन् वृत्ते भवति, कस्मिन् छन्दसि भवति? पंक्तिच्छन्दसि भवति। तर्हि पंक्तिच्छन्दस्का ऋक् आदिः यस्य प्रगाथस्य सः प्रगाथः पाङ्क्तः। पाङ्क्तः। तर्हि कथं प्रक्रिया भवति? पंक्ति एतत् प्रत्येक प्रक्रियामुक्त्वा समापय। पंक्ति बहूनां निद्रा आयाति इति मन्ये। पंक्ति सु, पंक्ति सु, पंक्ति इति अण् प्रत्ययः भवति। पंक्ति अण् प्रथमान्तशब्दः इति सुप्रत्ययः उक्तः पंक्ति इति। पंक्ति इति शब्दः प्रातिपदिकं, तस्मात् अण् प्रत्ययः। पंक्ति आ आदिवृद्धि, पाङ्क्ति आ इकारस्य लोपः यस्य इति च इति। पाङ्क्त आ पाङ्क्त। सुप्रत्ययरुते विसर्गे पाङ्क्तः, तदेव पाङ्क्तः इति रूपं भवति। पाङ्क्तः प्रगाथः इति। तस्य वार्तिकं वयं श्वः पश्यामः। इदानीं वयम् अत्र समाप्य